षष्ठः सर्गः पौरोच्छेकः। गते पुरोहिते रामस्नातो नियतमानसः सह पत्न्या विशालाक्ष्या नारायणमुपागमत्। प्रागृह्य शिरसा पात्रीं हविषो विधिवत्तपः महते दैवतायाज्यं जुहावज्ज्वलितेनले। शेषञ्च हविषस्तस्य प्राश्याशास्त्यात्मनः प्रियं ध्यायन्नारायणं देवं स्वास्तीर्णे कुशसंस्तरे। वाग्यतः सह वैदेह्या भूत्वा नियतमानसः श्रीमत्यायतने विष्णोः शिष्ये नरवरात्मजः। एकयामावशिष्टायां रात्र्यां प्रतिविबुध्यसः अलङ्कारविधिं कृत्स्नं कारयामास वेश्मनः। तत्र शृण्वन् सुखावाचः सूतमाघतवन्दिनां पूर्वां सन्ध्यामुपासीनो जजापयतमानसः। तुष्टावप्रणतश्चैव शिरसा मधुसूदनं विमलक्षोमसंवीतो वाचयामास तद्विजान्। तेषां पुण्याः घोषोऽथ गम्भीरमधुरस्तदा अयोध्यां पूरयामास तूर्यघोषानुनादितः। कृतोपवासन्तु तदा वैदेह्या सह राघवम् अयोध्यानिलयः श्रुत्वा सर्वः प्रमुदितो जनः। ततः पौरजनः सर्वः श्रुत्वा रामाभिषेचनं प्रभातां रजनीं दृष्ट्वा चक्रे शोभयितुं पुरीं। शुभाभ्रशिखराभेषु देवतायतनेषु च चतुष्पथेषु रथ्यासु चैत्यवट्टालकेषु च नानापण्यसमृद्धेषु वणिजामापणेषु च कुटुम्बिनां समृद्धेषु श्रीमत्सु भवनेषु च सभासु चैव सर्वासु वृक्षेष्वालक्षितेषु च ध्वजाः समुच्चिताश्चित्राः पताकाश्चाभवंस्तदा। नटनर्तकसङ्घानां गायकानां च गायतां मनःकरणसुखावाचः शुश्राव जनतां ततः। रामाभीष्टवयुक्ताश्च कथाश्चक्रुर्मिथो जनाः रामाभिषेके सम्प्राप्ते चत्वरेषु गृहेषु च बाला अपि क्रीडमाना गृहद्वारेषु सङ्घर्षः। रामाभिषेकसंयुक्ताश्चक्रुरेव मितः कथाः कृतपुष्पोपहारश्च धूपगन्धाधिवासितः। राजमार्गः गतः श्रीमान् पौरे रामाभिषेचने प्रकाशीकरणार्थं च निशागमनशङ्कया दीपवृक्षांस्तथा चक्रुरनुरथ्यासु शर्वतः। अलङ्कारं पुरस्यैवं कृत्वा तत्पुरवासिनः आकाङ्क्षमाणा रामस्य यौवराज्याभिषेचनं समेत्य सङ्घर्षः सर्वे चत्वरेषु सभासु च कथयन्तो मिथस्तत्र प्रशंसुर्जनाधिपम् अहो महात्मा राजायमिक्ष्वाकुकुलनन्दनः ज्ञात्वा यो वृद्धमात्मानं रामं राज्याभिषेक्षति। सर्वे ह्यनुगृहीता स्मो यन्नो रामो महीपतिः चिराय भविता गोप्ता दृष्टलोकपरावरः। अनुद्धतमना विद्वान् धर्मात्मा भ्रातृवत्सलः यथा च भ्रातृषु स्निग्धस्तस्थयामास्वापि राघवः। चिरञ्जीवतु धर्मात्मा राजा दशरथो नघः यत्प्रसादेनाभिषिक्तं रामं दक्ष्यामहे वयम्। एवंविधं कथयथां पौराणां शुश्रुवुः परे दिग्भ्यो विश्रुतवृत्तान्ताः प्राप्ता जानपदा जनाः। ते तु दिग्भ्यः पुरीं प्राप्ता द्रष्टुं रामाभिषेचनं रामस्य पूरयामासुः पुरीं जानपदा जनाः। जनौघैस्थैर्विसर्पद्भिः शुश्रुवे तत्र निस्वनः पर्वसूदीर्णवेगस्य सागरस्येव निस्वनः। ततस्तदिन्द्रक्षयसन्निभं पुरं दिदृक्षुभिर्जानपदैरुपागतैः समन्ततस्तस्वनमाकुलं बभौ समुद्रयादोभिरिवार्णवोदकम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे पौरोच्छेको नाम षष्ठः सर्गः।